एकादशस्कन्धः अथ पञ्चमोऽध्यायः रागं सुरुटि राजोवाच भगवन्तं मरिं प्रायो न भजन्त्यात्मवित्तमाः भगवन्तं मरिं प्रायो न भजन्त्यात्मवित्तमाः तेषां शान्तकामानां का निष्ठा विदितात्मनां शमस उवाच मुखबाहुरूपादेभ्यः पुरुषस्याश्रमैः सह चत्वारो चिक्किरे वर्णाः गुणैः विप्रादय पृथक् य येषां पुरुषं साक्षात् आत्मप्रभवमीश्वरं न भजन्ति अवजानन्ति स्थाना दृष्टाः पतन्त्यधः दूरे हरिकथा केचित् दूरे चाच्युतकीर्तनाः श्रियस्तूद्रादयश्चैव ते अनुकम्पा भवादृशाय विप्रो राजन्यवैश्यौ च हरेः प्राप्तापदान्तिकम् श्रौतेन जन्मनाथापि मुह्यन्ति आम्नायवादिनः कर्मण्यको विदा स्तब्धा मूर्खाः पण्डितमानिनः वदन्ति चाटुकान् मूढा ययामाद्यागिरोत्सुकाः रजसा घोरसङ्कल्पाः कामुका हि मन्यवः दाम्बिका मानिनः पापा विहसन्ति अच्युतप्रियान् वदन्ति ते अन्योन्यमुपासितस्त्रियो गृहेषु मैथुन्यपरेषु चाशिषः यजन्ति असृष्टानविधानदक्षिणम् नृत्यै परम् गृह्णन्ति पशून तद्विदः श्रिया विभूत्याभिजनेन विद्यया त्यागेन रूपेण बलेन कर्मणा जातस्वयेन अन्धधियस्तहीश्वरान् ततोऽवम् अन्यन्ति हरिप्रियान् खलाः सर्वेषु शश्वतनुभृत् स्ववस्थितम् यथा खमात्मानमभीष्टमीश्वरम् वेदोपगीतं च न शृण्वते बुधा मनोरथाना प्रवदन्ति वार्तया लोके व्यवायामिषमद्य सेवा नित्यास्तु जन्तोर्न हि तत्र चोदना व्यवस्थितिस्तेषु विवाहयज्ञसुराग्रहीरासु निवृत्तरिष्टाय धनं च धर्मैकपदं यतो वै ज्ञानं स विज्ञानमनुःप्रशान्ति गृहेषु युञ्जन्ति कलेवरस्य मृत्युं न पश्यन्ति दुरन्तवीर्यम् यद्घ्राणभक्षो विहितः सुरायाः तथा पशोरालभनं न हिंसा एवं व्यवायः प्रजया नरत्या इमं विशुद्धं न विदुस्वधर्णो एतु अनेवं विदो सन्तः स्तब्धाः सद् अभिमानिनः पशून् गृह्यन्ति विश्रद्धाः प्रेत्य खादन्ति ते च तान् विशन्तः परकायेषु स्वात्मानं मरिमीश्वरं मृतके सानुबन्धेऽस्मिन् बद्धस्नेहा पतन्त्यदः कैवल्य संप्राप्ता ये चातीताश्च मूढता त्रैवर्गिका हि अक्षिणिका आत्मानं घातयन्ति ते एत आत्महनो शान्ता अज्ञाने ज्ञानमानिनः सीदन्ति अकृतकृत्या वै कालध्वस्तमनोरथाः हित्वाध्यायाः सरचिता गृहापत्य सुकृच्छ्रियः तमो विशन्ति अनिच्छन्तो वासुदेव पराङ्मुखाः राजोवाच तस्मिन् काले स भगवान् किं वर्णः कीदृशो नृभिः नाम्ना वाक्येन विधिना पूज्यते तदिघोच्यता करभाजन उवाच कृतं त्रेता द्वापरं च कलिनित्येषु केशवः नानावर्णाभिधाकारः नानैव विधिरेज्यते कृते शुक्लश्चतुर्बाहुः चरिलो वल्कलाम्बरः कृष्णाजिन उपवीताक्षाने बिभ्रद्दण्डकमण्डलो मनुष्यासु तदा शान्ता निर्वैराः सुहृदः समाः यजन्ति तपसा देवं शमेन च दमेन च हंसः सुपर्णो वैकुण्ठो धर्मो योगेश्वरे बलः ईश्वरः पुरुषो अव्यक्तः परमात्मा इति गीयते त्रेतायां रक्तवर्णोऽंसौ चतुर्बाहुः त्रिमेखलः हिरण्यकेशः त्रय्यात्मा शुक्ष्मुवाद्युपलक्षणः तं तदा मनुजा देवं सर्वदेवमयं हरिम् यजन्ति विद्यया त्रय्यादिर्निष्ठा ब्रह्मवादिनः विष्णुर्यज्ञः पृष्टिगर्भः सर्वदेव उरुक्रमः
शाकपरिजयन्तश्च उरुगा इति लीयते द्वापरे भगवान् श्यामः पीतवासः निजायुधः श्रीवत्सादिभिरङ्कैश्च लक्षणैः उपलक्षितः तं तदा पुरुषं मर्त्या महाराजोपलक्षणम् यजन्ति वेदतन्त्राभ्यां परं जिज्ञासवो नृप नमस्ते वासुदेवाय नमः संकर्षणाय च प्रद्युम्नाय अनिरुद्धाय तुभ्यं भगवते नमः नारायणाय ऋषये पुरुषाय महात्मने विश्वेश्वराय विश्वाय सर्वभूतात्मने नमः इति द्वापर उद्वेश स्तुवन्ति जगदीश्वरं नानातन्त्रविधानेन कलौ अपि यथा शुभो कृष्णवर्णं तु च कृष्णम् साङ्गोपाङ्गास्त्रभाषणौ यज्ञैः सङ्कीर्तनः प्रायैः यजन्ति हि सुमेधसः ध्येयं सदा परिभवग्नमभीष्टदोहम् तीर्थास्पदं शिव विरिञ्जिनुतं शरण्यं भृत्यार्तिहं प्रणतपालभवाब्धिपोतं वन्दे महापुरुषते चरणारविन्दं वन्दे महापुरुषते चरणारविन्दं त्यक्त्वा सुदुस्तिज सुरेप्सितराज्यलक्ष्मीं धर्मिष्ठ आर्यवचसा यदगाधरण्यं पायामृगं दयितयेप्सितमन्वधावत् वन्दे महापुरुष ते चरणारविन्दं वन्दे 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 महापुरुषा ते चरणारविन्दम् एवं युगानुरूपाभ्या भगवान् युगवर्तिभिः मनुजैर्युज्यते राजन् श्रेयसाम् ईश्वरो हरिः कलिं सबाधयन्त्यार्या गुणज्ञाः सारभागिनः यत्र संकीर्तनेनैव सर्वः स्वार्थः अभिलभ्यते न ह्यतः परमो लाभः देहिनां भ्राम्यतामिह यतो विन्देत परमां शान्तिं नश्यति संस्मृतिः यतो विन्देत परमां शान्तिं नश्यति संस्मृतिः तादृश प्रजा राजन् कलौ विच्छन्ति सम्भवं खलु खलु भविष्यन्ति नारायण परायणाः क्वचित् क्वचिन् महाराज द्रविडेषु च भूरिशः ताम्रपर्णी नदी यत्र कृतमालापयस्विनी कावेरी च महापुण्या प्रतीची च महानदी ये पिबन्ति जलं तासां मनुजा मनुज ईश्वर प्रायो भक्ता भगवती वासुदेवे अमलाशया देव ऋषि भूतात्म ऋणां पितॄणाय न किङ्करो नाय मृडीचराधिन् सर्वात्मनाय शरणं शरण्यं गतो मुकुन्दं परिहृत्य कर्तं स्वपादमूलं भजतः प्रियस्य त्यक्तान्यभावस्य हरिः परेशः विकर्मयच्चोत्पतितं कथञ्चित् धुनोति सर्वं हृदि सन्निविष्टः नारद उवाच धर्मान् भागवतान् इत्थं श्रुत्वा मिथिलेश्वरः जायन्ते यान् मुनिं प्रीतः स उपाध्यायो हि अपूजयत् ततो अन्तर्दधिरे सिद्धाः सर्वलोकस्य पश्यतः राजा धर्मानुपातिष्ठन् अवाप परमां गतिं त्वमप्येतान् महाभाग धर्मान् भागवतान् श्रुतान् आस्तितः श्रद्धया युक्तः निस्सङ्गो यास्यसे परं युवयो खलु दम्पत्योः यशसा पूरितं जगत् पुत्रं पुत्रतामघमद्यद्वा भगवान् ईश्वरो हरिः दर्शनालिङ्गनालापैः शयनादनभोजने
आत्मा वा पावित कृष्णे पुत्रस्नेहं प्रकुर्वतो वैरेणयं नृपदयः शिशुपालपौण्ड्रशल्वा शाल्वादयो गतविलास विलोकनाद्येः ध्यायन्त आकृतधियः शयनासनादो तत्साम्यमापुर अनुरक्तधिया पुनः किम् पापत्य बुद्धिमकृताः कृष्णे सर्वात्मनीश्वरे माया मनुष्य भावेन गूढैश्वर्ये परे व्यये भूभारासुरराजन्य हन्तव्ये गुप्तये सता अवतीर्णस्य निर्वृत्यै यशो लोके वितन्यते श्रीशुकोवाच एतत् श्रुत्वा महाभागो वसुदेवो अतिविस्मितः देवकी च महाभागा जगतुर्मोहमात्मनः इतिहासमिमं पुण्यं धारयेद्यत्समाहितः स विदूय इह शमलं ब्रह्म भूयाय कल्पते। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे पञ्चमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द। प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।